श्रीपरमात्मने नमः अथद्वादशोऽध्यायः अर्जुन उवाच एवम् सततयुक्ता ये भक्तास्त्वाम् पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषाम् योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तम् पर्युपासते सर्वत्र गमचिन्त्यम् च कूटस्थमचलम् ध्रुवम् सन्नियमेन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति सर्वभूतहिते सर्वभूतहितेरताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन माम् ध्यायन्त उपासते येषामहम् समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्थ मय्यावेषितचेतसाम् मय्येव मन आदत्स्व मयि बुद्धिम् निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वम् न संशयः अथचित्तम् समाधातुम् न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुम् धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागम् ततः कुरु यतात्मवान् हि ज्ञानाद्ध्यानम् विशिष्यते ध्यानात् कर्मफलत्यागस्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानाम् मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सतत योगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षश्रुचिरदक्ष उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः समे प्रियः यो न रुष्यति न द्वेष्टि न शोचति न शुभाशुभपरित्यागी भक्तिमान्यः प्रियः समः च मित्रे च तथामानापमानयो शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिके प्रियो नरः ये तु धर्म्यामृतमिदम् यथोक्तम् पर्युपासते श्रद्दधाना मत्परमा भक्तास्तेतीव मे प्रियाः हरि ओम् द्रत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः